परिभवग्नमभीष्टदोहं तीर्थास्पदं शिवविरञ्चिनुतं शरण्यं भृत्यार्तिहं प्रणतपालभवाब्धिपूतं वन्दे महापुरुषते चरणारविन्दं वन्दे महापुरुषते चरणारविन्दम्। वेदस्तुतेः यः प्रथमः श्लोकः तस्य विषये गतदिने किमपि उक्तम्। तत्र विचारितं यत् श्रुतयः भगवन्तम् अवोचन् त्वं जीवानां मायां जहि। जीवाः केचन स्थावर शरीराः सन्ति, केचन च जंगम शरीराः। वृक्षादयः स्थावर शरीराः, नरादयः जंगम शरीराश्च। एतेषाम् अगजगदोकशां त्वं मायां जहि। त्वमेव सकलानां शक्तीनां उद्बोधकः असि। अत्र निगमः प्रमाणं वर्तते। निगमस्य त्वयि प्रवृत्तिः तदा भवति यदा त्वम् अजया मायया क्रीडसि। मायोपाधिं भवन्तं निगमः बोधयति। तत्र एवं यदा श्रुतिभिः प्रतिपादितं तदा भगवता प्रश्नः क्रियते इति उद्भावना श्रीधरस्वामिनः अस्ति। भवत्यः श्रुतयः वदन्ति यत् निगमः माम एव प्रतिपादयति। अहमेव सकलानां शक्तीनाम् उद्बोधकः इति। किन्तु बहूनि श्रुतिवाक्यानि सन्ति यानि इन्द्रस्य वर्णनं कुर्वन्ति, अग्नेः स्तवनं कुर्वन्ति, वरुणस्य स्तवं विदधति च। यथा श्रुतिः अस्ति इंद्रो यातः अवसितस्य राजा। इंद्रः यः वर्तते स एव यातः
यातः यातः जंगमस्य अवसितस्य स्थावरस्य जड़ जंगमात्मकस्य जड़ चेतनात्मकस्य जगतः राजा शासकः ऐश्वर्यवान् इंद्रः वर्तते। अतः कथं वक्तुं शक्यते यत् निगमः मामेव प्रतिपादयति। पुनः अग्निर्मूर्धा दिवः ककुत् इति अग्निं तथा वर्णयति। एष प्रश्नः भगवत पक्षतः कर्तुं शक्यते। अन्येपि इंद्रादयः देवाः समग्रैश्वर्यसम्पन्नत्वेन श्रुतिभिः प्रतिपाद्यन्ते। अतः कथम अहमेव तथा अस्मि इति प्रश्नस्य उत्तरं दातुं द्वितीयः श्लोकः वर्तते। अयं वेदस्तुतेः द्वितीयः श्लोकः, किन्तु वेदस्तुत्यध्यायस्य 14 श्लोकः। स श्लोकः वर्तते बृहदुपलब्धमेतद् अवयन्त्यवशेषतया यत उदयास्तमयौ मृदिवा विकृतात् अतरिषयो दधुस् त्वयि मनोवचनाचरितं कथमयथा भवन्ति भुवि दत्तपदानि नृणाम्। बृहदुपलब्धमेतदवयन्त्यवशेषतया यत उदयास्तमयौ मृदिवा विकृतात् अतरिषयो दधुस् त्वयि मनो वचनाचरितं कथमयथा भवन्ति भुवि दत्तपदानि नृणाम्। अत्र पदच्छेदः कर्तव्यः। तो बृहत् उपलब्धम एतत् अवयन्ति। बृहत् इति बृहधातोः शत्री प्रत्ययान्तम् एतत् पदं वर्तते। नपुंसकलिंगे अस्ति बृहत् बृहति बृहन्ति इति रूपं भवति। तो बृहत् इति द्वितीयायाः एकवचनं वर्तते। बृहत् शब्दस्य अत्र अर्थः वर्तते ब्रह्म। तो ब्रह्म परमात्मानम् इत्यर्थः। उपलब्धम् उपसर्गः दुर्लभश लाभे लभधातुः त प्रत्ययः भवति उपलब्धम्। उपलब्ध शब्दस्य अर्थः प्राप्तम् ज्ञातम् उपलब्धम्। एतत् इदम्
एतद् शब्दस्य द्वितीयायाः एकवचनान्तं पदम् अवयन्ति अवशेषतया, अवयन्ति अवशेषतया यन संधिः, अव उपसर्गः इण धातुः लट् लकारस्य बहुवचनान्तं रूपम् अवयन्ति। अस्य अर्थः अवगच्छन्ति, जानन्ति इति अर्थः। अवशेषतया, अवशेषस्य भावः अवशेषता, तया अवशेष शब्दस्य अत्र अवशेष शब्दात् तल प्रत्यये कृते अयं शब्दः निष्पद्यते। अवशेषता, अवशेष इति शब्दः यः वर्तते तत्र अव उपसर्गः शिश धातोः अत्र घञ् प्रत्ययः कर्मणि वर्तते। अवशिष्यते इति अवशेषः, यः पदार्थः अवशिष्टः भवति स एव अत्र अवशेष शब्देन उच्यते। यथा घटे नष्टे मृत्तिका अवशिष्टा भवति, अतः घटस्य अवशेषः मृत्तिका वर्तते। अवशिष्यते इति अवशेषः, तस्य भावः अवशेषता, तया अवशेषतया, शेषत्वेन अवशिष्टत्वेन अवशिष्टतया इत्यर्थः। अग्रे वर्तते यत उदयास्तमयौ, यत यद इति सर्वनाम अस्ति, ततः तसिल प्रत्ययः वर्तते, तर्हि यतस् भवति। यतस् इति सकारस्य रुत्वं भवति। यतर अग्रे उकारः वर्तते, अतः अत्र रकारस्य स्थाने रेफस्य स्थाने भो भगो अघो अपूर्वस्य योषि इति सूत्रेण यकारः भवति। तर्हि यत य उ इति भवति। तदनन्तरम् अत्र यकारस्य लोपः भवति। लोपः शाकल्यस्य इति सूत्रेण, अतः अत्र वर्तते यत उदयास्तमयौ। पुनः यकार लोपस्य असिद्धत्वात् अत्र पुनः संधिः न भवति। यतः यस्मात्, यस्मात् अर्थात बृहतः, यस्मात् ब्रह्मणः इति यतः शब्दस्य अर्थः वर्तते। अग्रिमः वर्तते
उदयास्तमयौ उदयश्च अस्तमयश्च उदयः वर्तते उत्पत्तिः अस्तमय शब्दस्य अर्थः वर्तते अस्तगमनम् अदर्शनम् अस्तम अदर्शने इति तत्र अमरकोशे प्रतिपादितं। तर्हि उदयश्च अस्तमयश्च उदयास्तमयौ द्वन्द्व समासः वर्तते। एवं च अग्रे उदयास्तमयौ इत्यस्य उत्पत्ति प्रलयौ उत्पत्तिश्च प्रलयश्च इति अर्थः। अग्रे वर्तते विकृतेः विकृति शब्दः अत्र विकारस्य बोधकः विः इति उपसर्गः अस्ति। डुक्रीयकरणे क्री इति धातुः वर्तते। तस्मात् तिन् प्रत्यये कृते विकृति शब्दः भवति। अयं स्त्रीलिंगः शब्दः अस्य विकृतेः इति षष्ठ्यन्तं रूपं वर्तते। विकृति शब्दस्य विकारस्य इत्यर्थः। मृत्तिकायाः विकारः कार्यं वर्तते घटः। अतः विकृति शब्देन अत्र कार्यं ग्राह्यम्। अग्रे वर्तते मृदी मृद शब्दः अस्ति। अस्य अर्थः भवति मृत्तिका। तस्य शब्दस्य सप्तम्याः एकवचनान्तं रूपं वर्तते मृदी। मृद शब्दस्य अर्थः भवति मृत्तिका। तो मृदी मृत्तिकायाम् इत्यर्थः भवति। मृत् शब्दस्य मृद इति शब्दस्य मृदी मृत्तिकायाम्। अग्रे वर्तते वा विकृतात्। अत्र संधि विच्छेदः कर्तव्यः। वा अविकृतात् अकः सवर्णे दीर्घः इति दीर्घः संधिरत्र वर्तते। अतः अत्र वा अविकृतात् इति छेदः। अत्र वा शब्दः उपमायाः बोधकः वर्तते। व शब्दः वा शब्दः इव शब्दश्च उपमायाः सादृश्यस्य बोधकाः शब्दाः सन्ति। अतः वा इति शब्दस्य अर्थः यथा यथा मणिओष्ट्रस्य लम्बेते प्रियो वत्सतरौ मम इति महाभारत प्रयोगे वा शब्दस्य प्रयोगः कृतः इति वैयाकरणाः वैयाकरण सिद्धांत कौमुद्यां
पाठयन्ति एव मणि वा उष्ट्रो, तो वा शब्द है यथार्थः। अग्रे अविकृतात्, विकृत शब्दः वि उपसर्गः क्री धातु अक्त प्रत्ययः, अत्र कर्मणि वर्तते अक्त प्रत्ययः, पुनः नय तत्पुरुष समासः, तर्हि अविकृतम् इति रूपं भवति। अविकृतात् इति पंचम्यन्तं रूपं वर्तते। विकाररहितात्, यः पदार्थः विकाररहितः भवति स अविकृतः उच्यते। यथा मृत्तिका एव अवशेषः भवति अन्ये घटादयः पदार्थाः, तस्य विकाराः सन्ति, मृत्तिका तु अविकृता वर्तते। अविकृतात् इति विशेषणम् अस्ति, यतः इति पदेन बोध्यस्य बृहतः ब्रह्मणः परमात्मनः एतत् विशेषणम् अविकृतात् यतः इति। अग्रे वर्तते अतः, अस्मात् कारणात्, इदं शब्दात् तसिल प्रत्ययः अतस् ऋषयः, अत्रापि सा एव संदेह प्रक्रिया भवति। सकारस्य स्थाने ऋत्वं भवति, पुनः भो भगो इति सूत्रेण यत्वं भवति, यकारस्य लोपः भवति, पुनः यकार लोपस्य सिद्धत्वात् अत्र गुणसन्धि न भवति। अतः इति पदस्य अर्थः वर्तते अस्मात् कारणात्। ऋषयः, अत्र ऋषि शब्दः ह्रस्व ईकारान्तः, तस् पुल्लिङ्गः, तस्य बहुवचनं ऋषयः। अत्र एक शेषः वर्तते। ऋषि शब्दस्य अर्थः भवति वेदः अपि मन्त्रः अपि, एवं ऋषि शब्दस्य मंत्रद्रष्टा अपि अर्थः भवति। अर्थात ऋषि शब्दस्य अर्थः वेदः अपि भवति, एवं वेदस्य द्रष्टारः ये विश्वामित्रवसिष्ठादयः सन्ति, तेपि ऋषिपदेन वाच्याः भवन्ति। अतः अत्र वेदवाचकस्य ऋषि शब्दस्य एवं च वेददृष्टिरूपार्थवाचकस्य ऋषि शब्दस्य एक शेषः वर्तते। ऋषयश्च इति ऋषयः, तर्हि अर्थः भवति वेदाः वेदद्रष्टारश्च। ये वेदद्रष्टारः सन्ति, ये च वेदाः सन्ति, मंत्राः सन्ति, ते इत्यर्थः। अत्र बहुवचने ऋषयस् जस् प्रत्यये ऋषयस् भवति, सकारस्य अत्रापि ऋत्वं भवति, तर्हि ऋषय र भवति। अत्र हसि च इति सूत्रेण रेफस्य स्थाने उकारः भवति, पुनः आद्गुणः, अतः ऋषयो अत्र जातम्। अग्रे द वर्णः वर्तते, हस् प्रत्याहारस्थः वर्णः। तो ऋषयः वेदद्रष्टारः वेदाश्च। अग्रे वर्तते दधुः, दुधाय धारण पोषणयोः
धारणार्थे पोषणार्थे च धा धातुः वर्तते तस्य धा धातोः लिट् लकारे परस्मैपदे प्रथम पुरुषे बहुवचनान्तं रूपं भवति दधुः। दधौ दधतुः दधुः अस्य अर्थः भवति धारितवन्तः धृतवन्तः किल। दधुः अत्रापि दधुस् वर्तते सकारस्य रेफः जातः रेफस्य स्थाने विसर्गः जातः पुनः विसर्जनीयस्य सः इति अनेन सः जातः किन्तु संधि विच्छेदः भवति। दधुः त्वयि त्वयि युष्मत् शब्दस्य सप्तम्यन्तं रूपं वर्तते। अत्र युष्मद् इति पदं युष्मत् शब्दः परमात्मनः कृते प्रयुक्तम् अतः त्वयि परमात्मनि बृहति ब्रह्मणि इति त्वयि पदस्य अर्थः भवति। अग्रिमं पदं वर्तते मनोवचनाचरितम्। अत्र मनश्च वचनं च इति मनोवचने द्वन्द्वसमासः। तदनन्तरम् आचरित शब्देन षष्ठी तत्पुरुष समासः मनोवचनयोः आचरितम्। तो मनोवचने इति द्वन्द्व समासः तस्मात् आचरित इति पदं वर्तते। द्वन्द्वान्ते श्रूयमानस्य पदस्य प्रत्येकं सम्बन्धः भवति तर्हि अत्र अर्थः भविष्यति मनसः आचरितं वचनस्य आचरितं। मनः इति शब्देनापि आचरित शब्दः योजनीयः एवं वचन शब्देनापि आचरित इति शब्दः योजनीयः। मनसः वचनस्य च आचरितम्। अत्र आचरित शब्दस्य अर्थः द्विविधः वर्तते। एकम् आचरणम्। आचरणम् अत्र वर्तते तात्पर्यम्। पुनः वचनाचरितं वर्तते वचनस्य शब्दस्य आसमन्तात् चरणम् अभिधानं बोधनम्। अत्र वाक्यार्थ बोधन प्रसंगे कथयिष्यते यत् ये ऋषयः वेदद्रष्टारः मंत्रद्रष्टारः सन्ति ते मनसः भगवती एव तात्पर्यं धारितवन्तः। तात्पर्य रूपस्य अर्थस्य अन्वयः वेद दृष्टिभिः भविष्यति एवं शब्दस्य आचरणं शब्देन अभिधानम् अस्य सम्बन्धः ऋषिपदवाच्येन मंत्रेण ऋषिपदवाच्यै मंत्रै भविष्यति इति अग्रे कथयिष्यते। अत्र मनोवचनाचरितम् इति द्वितीयान्तं पदं
नपुंसकम एकवचनं च कथम इति पूर्वमपि आगतम् किम इति सर्वनाम्नः थमु प्रत्ययः भवति कथम इति शब्दः निष्पद्यते अस्य अर्थः वर्तते केन प्रकारेण अयथा इति अव्ययपदं न यथा अयथा यथा न यथा अयथा अनन्यथा इति अर्थः वर्तते। एतस्य भावः स्पष्टीकरिष्यते। अग्रे वर्तते भुवि इति पदं। भू शब्दः पृथिवीवाचकः स्त्रीलिंगः अस्य सप्तम्याः एकवचने रूपं भुवि इति वर्तते। अस्य अर्थः भूमौ पृथिव्याम् इत्यर्थः। दत्तपदानि दत्तानि च इमानि पदानि। दत्त शब्दः दा धातोः क्त प्रत्यये कृते निष्पद्यते। दात भवति ततः दा धातोः स्थाने दद आदेश भवति। दादेर धातोर्घः इति सूत्रेण तर्हि दत्त दत्तं समर्पितम् इत्यर्थः। न्यस्तं यथा कपोले उपाध्यायेन शिष्यस्य कपोले चपेटिका न्यस्ता। खंडिकोपाध्यायः शिष्याय चपेटिकां ददाति। तत्र दा धातोः अर्थः न्यासः स्थापनं वर्तते। अत्रापि दत्त शब्दस्य अर्थः वर्तते न्यस्तानि स्थापितानि। पद शब्दस्य अर्थः अत्र चरणानि चरणाः। चरण शब्दः उभयलिङ्गः। दत्तानि पदानि स्थापितानि चरणानि इति अर्थः। अत्र दत्तपद इति नपुंसकं वर्तते। तस्य बहुवचनान्तं रूपम् अस्ति दत्तपदानि नपुंसकलिङ्गे। स्थापितानि चरणानि स्थापिताः न्यस्ताः पादाः इत्यर्थः। अग्रिमं वर्तते नृणाम्। अत्र नृ शब्दः तस्य अर्थः मनुष्यः वर्तते। नानरो नरः इति रूपं भवति। अत्र षष्ठ्या बहुवचनान्तं रूपं वर्तते नृणाम्। नृ इति ऋकारः वर्तते। अतः अत्र ऋवर्णान्नस्य णत्वं वाच्यम् इति सूत्रेण नाम इति आम नाम इति नुटि कृते जा विभक्ति वर्तते। तस्याः णत्वं जातम्। यदि ऋवर्णान्नत्वं वाच्यम् इति वार्तिकं खण्ड्यते तदा तु ऋकार मध्ये रेफः स्वीक्रियते। अतः ततः एव अत्र अट्कुप्वाङ् इति सूत्रेण एव णत्वं भविष्यति। अत्र प्रश्नः भवति नृ इति नाम अग्रे वर्तते तर्हि नामी परे दीर्घः भवति। तर्हि नृणाम् इति स्यात् पितॄणाम् इति स्यात्। किन्तु अत्र भगवता व्यासेन नृणाम् इति प्रयोगः कृतः। अतः नृच इति कारणात् विकल्पेन नृ शब्दस्य नामी परे
ह्रस्वः भवति। अतः नृणां मनुष्याणाम् इति वर्तते अस्य अर्थः। एवं बृहत् शब्दस्य अर्थः ब्रह्म, उपलब्ध शब्दस्य अर्थः वर्तते प्राप्तं ज्ञातं। एतत् शब्दस्य अर्थः वर्तते इदं, यत् प्रकरण प्राप्तं तत् इदं वर्तते। एवं च अवयन्ति, जानन्ति, अवशेषतया, अवशिष्टतया, यतः बृहतः परमात्मनः उदयास्तमयो उत्पत्ति प्रलयो विकृतेः विकारात् मृदि मृत्तिकायां वा यथा अविकृतात् विकार रहितात्। अतः अस्मात् कारणात् ऋषयः मंत्रद्रष्टारः, मंत्राश्च वेदद्रष्टारः, वेदाश्च दधुः धारितवन्तः धृतवन्तः किल त्वयि त्वयि परमात्मनि मनोवचनाचरितं। मनसः वचनस्य च आचरितम् आचरणम्। आचरित शब्दस्य व्यापार रूपः अपि अर्थः कर्तुं शक्यते। मनोव्यापारं मंत्रद्रष्टारः दधुः, एवं शब्द व्यापारं त्वयि मंत्राः वेदाः दधुः। कथं केन प्रकारेण अयथा अनन्यथा भवन्ति। भूधातुः भवन्ति, भवति, भवतः, भवन्ति। भुवि पृथिव्यां दत्तपदानि न्यस्तचरणानि नृणां मनुष्याणाम् इति वर्तते अस्य पद्यस्य पदार्थः। एवमद्य पदानि तदर्थाश्च यथामति अत्र प्रतिपादितानि। पुनः अग्रिमे दिने अस्य वाक्यस्य अर्थः स्वामिनः अनुसारेण प्रतिपादयिष्यते। ओम शांति शांति शांति।